श्री परमात्मने नमः। द्वादशोऽध्याय भक्तियोग। अर्जुन उवाच एवं सततयुक्ताये भक्तस्तं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशमनो मे मां नित्ययुक्ता उपासते चतुर्मायापरियोपेदास्ते मे युक्ततमा मताः। ये चाक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च मूढस्थं मदनुग्रहम् संयम्येन्द्रियोग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते क्लेशोऽधिकतरतेषाम् अव्यक्तसततेषाम् अव्यक्तानि गते दुःखं देववद्भिर्यगामते ये तु सर्वाणि कर्माणि मयि सन्न्यस्यमत्पराः अनन्येन योगेन मां उपासते तेषामहं समुद्धृता मृत्युसंसारसागरात् भवामि यथार्थो मय्यावेशिततेषां मय्येव मन अर्धस्थं मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अथ ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासे योगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासे समर्थोषि मत्कर्मो परमो भव मदर्थो मां कर्माणि कुर्वन् सिद्धिमवेष्यसि अथैतो शक्तोषि कर्तुं मदयोगमस्थिता सर्वकर्मफलत्यागः ततः पूजयात्मकः श्रेयो हि ज्ञानाभ्यासः ध्यानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरन्तरम् अत्यष्टा सर्वभूतानां मैत्रकरुणा एव च निर्ममो निरहङ्कारो समदुःखसुखक्षमी सन्तुष्टो सततं योगी यतमादिर्निश्चयः मय्यर्पितो मनोबुद्धिः यो मद्भक्तसमेप्रियः यस्मान्नोदितये लोको लोकान्नोदितते च यः हर्षामर्षभयोदेवैर्मुक्तो यस्त्वमेप्रियः अनपेक्षो शुचिर्दक्षो उदासीनो गतव्यः सर्वारम्भपरित्यागी यो मद्भक्तसमेप्रियः यो नामशोहि न द्वेष्टि न शतति न काङ्क्षति शुभाशुभो परित्यागी भक्तिमानमेप्रियः समशौत्रो च मित्रे च तथा मानवमानः शीतोष्णो सुखदुःखेषु समो सङ्गो विवर्जितः तुल्यमिन्द्रस्तुतिर्मोहि सन्तुष्टो येन केनचि अनिकेतस्थिरोऽपि भक्तिमानोऽप्रियो नरः ये तु धर्मामृतो वेदं यतः परिभासते श्रद्धावान् मत्परमा भक्तस्तेति भवेभ्यः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ